अथ पञ्चमं दशकम् व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक् प्राकृतप्रक्षये मायां गुणसाम्यरुद्धविकृतौ त्वय्या ्युश्च तदामृतं च समभुन्नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथा किल परानन्दप्रकाशात्मना कालः च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता तेषां नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत्सम्भवः एवं च द्विपरार्धकालविगता वीक्षा सिसृक्षात्मिका बिभ्राणे त्वयि चुक्षुभेतृभुवनि भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्य सहायक्रिया मायासन्निहितो प्रविष्टवपुष साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादि प्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेस्मिन् खलु निर्विकल्पमहमित् क्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक क्रमात्रिविधतामासाध्य वैकारिको भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्क पाश्यश्विनः वन्हीन्द्राच्युतमित्रकान् श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्यन्वितम् तच्चान्तःकरणम् विभो तव बलात् सत्त्वां शयेवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसां पुनः तन्मात्रम् नभसो मरु पुरपते शब्दो जनित्वद्बलात् शब्दाद् व्योमततः सर्जितविभो स्पर्शं ततो मारुतम् तस्माद्रूपमतो महोथ च रसं तोयं च गन्धं मही एवं माधवपूर्वपूर्वकलनादाद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमेभिस्तदा त्वं नानाविधसूक्तिभिर्नुत गुणस्तत्त्वान्यमुन्याविशन् चेष्टा शक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाह अण्डं तत् खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृथाश्चतुर्दश जगत् रूपं विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि यस्व सर्वामयात् श्रीहरये नमः